आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थ तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं च विभावशुः नवं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। इति सूर्यद्वादश नाम स्तोत्रम्।